श्रीगणेशाय नमः। श्रीहनुमते नमः। आपदुद्धारक श्रीहनुमतस्तोत्रम्। ॐ अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे पाठे विनियोगः। ध्यानम् चन्द्राभं चरणारविन्दयुगलं कौपीनमोञ्जीधरम् नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतम् हस्ताभ्यामवलम्ब्य चाञ्चलमिथो हारावलीकुण्डलम् बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं हुं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारी नाञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति नापदः। वज्रदेहाय कालाग्नि रुद्रायामित तेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायस्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचार। ॐ अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता
मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे पाठे विनियोगः। ध्यानम् चन्द्राहं चरणारविन्दयुगलं कौपीनमोञ्जीधरम् नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतम् हस्ताभ्यामवलम्ब्य चाञ्चलमिथो हारावलीकुण्डलम् बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं हुं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारी नाञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति नापदः। वज्रदेहाय कालाग्नि रुद्रायामित तेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायस्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठे प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचार। ॐ अस्य श्री हनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे पाठे विनियोगः। ध्यानम् चन्द्राहं चरणारविन्दयुगलं कौपीनमोञ्जीधरम् नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतम्
कृतं हस्ताभ्यामवलम्ब्य चाञ्चलमिथो हारावलीकुण्डलम् बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं हुं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारी नाञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति नापदः। वज्रदेहाय कालाग्नि रुद्रायामित तेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायस्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। ॐ अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे पाठे विनियोगः। ध्यानम् चन्द्राहं चरणारविन्दयुगलं कौपीनमोञ्जीधरम् नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतम् हस्ताभ्यामवलम्ब्य चाञ्चलमिथो हारावलीकुण्डलम् बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु
मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारी नाञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति नापदः। वज्रदेहाय कालाग्नि रुद्रायामित तेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायस्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचार। ॐ अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे पाठे विनियोगः। ध्यानम् चन्द्राभं चरणारविन्दयुगलं कौपीनमोञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्चलमिथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु। मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम
शोकदुःखभयापः तापत्रयस्य संहारी नाञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति नापदः। वज्रदेहाय कालाग्नि रुद्रायामित तेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायस्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचार। ॐ अस्य श्री हनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे पाठे विनियोगः। ध्यानम् चन्द्राभं चरणारविन्दयुगलं कौपीनमोञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतम् हस्ताभ्यामवलम्ब्य चाञ्चलमिथो हारावलीकुण्डलम् बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारी नाञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता
गतः सम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति नापदः। वज्रदेहाय कालाग्नि रुद्रायामित तेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायस्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। ॐ अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे पाठे विनियोगः। ध्यानम् चन्द्राभं चरणारविन्दयुगलं कौपीनमोञ्जीधरम् नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतम्। हस्ताभ्यामवलम्ब्य चाञ्चलमिथो हारावलीकुण्डलम् बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं हुं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारी नाञ्जनेय नमोऽस्तु ते। आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतः सम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते
शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति नापदः। वज्रदेहाय कालाग्नि रुद्रायामित तेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायस्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा।